अस्माभिः प्रयासस्तु विहितमस्ति। एपि दोषाः भवन्ति, दोषान् अस्माकं वा मम इति चिन्तयन्तु। ये सगुणाः भवन्ति, सद्गुणाः भवन्ति, अन्य वंशान्तरं वा आगामी सन्ततेः कृते तद् दातव्यमस्ति। किमपि अस्माभिः अत्र मातुः गर्भात् मरणपर्यन्तम् अभ्यासस्तु अस्माभिः करणीयमस्ति। समाजे यत्किमपि आवश्यकता अस्ति तत् साररूपेणेव अत्र दत्तवन्तः। आजीवनम् अस्माभिः पठनीयं भवति। नूतनविषयाः इदानीं यदा NEP 2020 यथा आगतमस्ति तद्वत् नूतनविषयाः नूतनज्ञानमपि अस्माकं कृते आवश्यकता भवति। तदनन्तरं कादम्बर्यां सुखनासोपदेशे यदा सः राजकुमारः राजा भविष्यति तदनन्तरं यः कोऽपि उपदेशं स्वीकर्तुं सः समर्थः न भविष्यति। यथा वयम् अधिकारं वा यत्किमपि अस्माकं पार्श्वे भवति तद् अस्माकं पार्श्वे अस्ति इति वयं सर्वज्ञाः इति चिन्तयित्वा नूतनज्ञानस्य स्वीकरणं यदा न भविष्यति तस्माकम् उन्नतिः तत्रैव स्थगनं भवति। तस्मात् बालादपि सुभाषितम् इति वदन्ति। अनन्तरं बहुवारं तु अहं वदामि B.Ed अस्माभिः कृतम् इत्युक्ते केवलम् अध्यापकाः एव न, यावत् उच्चतया यत्किमपि प्राप्तव्यं तन्निमित्तम् एतत् प्रथमसोपानमस्ति। एतदेव अन्तिमसोपानम्, एतदेव अन्तिमतलम् इति चिन्तयामः तदानीं तथा विकासः न भवति। तस्मात् अनवरतं प्रयासरताः भवन्तु। बहु कष्टेन अत्र आगतवन्तः, वर्षद्वयं स्थित्वा भवतः कार्यं समाप्य इतः गच्छन्तः सन्ति। अस्माकं कृते वर्षद्वयं भवतः अस्माकं पार्श्वे सन्ति। वयं मिलित्वा पठनपाठनं कृतवन्तः। एतत् आजीवनमपि चलति। एकवारम् अस्माकं सम्बन्धः यदस्ति मरणपर्यन्तं भवति इति चिन्तयित्वा तदनुगुणं वयं सङ्घीयशक्तिः खलु ये कदापि समस्या भवति, समस्यायाः समाधानार्थं वयं मिलित्वा भवामः। सुखेषु सर्वे भवन्ति, परन्तु कष्टे यदि भवन्ति तदेव अस्माकं संस्कृतसमाजस्य कृते बहु कष्टाः भवन्ति। तान् दूरीकृत्य उत्तमजीवनं यापनाय वयं मिलित्वा कार्यं कुर्मः। धन्यवादः।